request Honorable Member Sri Dut Kumar Mondol, elected from constituency number 290, that is Moureshwar constituency, to please make and subscribe an oath or affirmation. Dut Kumar Mondol. আমি अहम दुत्कुमार मंडल यह विधानसभायाः निर्वाचितः सदस्य अस्मि। ईश्वरस्य शपथं स्वीकरोमि यत् अहं विधि द्वारा स्थापितं भारतस्य संविधानं प्रति सत्यां श्रद्धां निष्ठां च रक्षयिष्यामि। अहं भारतस्य प्रभुतां अखण्डतां च अक्षुण्णां रक्षयिष्यामि। यत् पदम् अहं गृह्णामि तस्य कर्तव्यानां श्रद्धापूर्वकं निर्वहणं करिष्यामि।